श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 77। सैरन्ध्यास्तदनुचिरं स्मरातुराय यातो भूसुललितमुद्धवेन सार्धम् आवासं तदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमादधतीं मुदा रहसितां रमयां च कृषे सुखम् पृष्टावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुधयेव कामम् सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम् ततो भवान् देवनिशासु कासु चेत् मृगीदृशां तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदाः सात्वततन्त्रविद्बभौ अक्रूरमन्दिरमितोऽथ बलोद्दवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागतपाण्डवेय वृत्तं विवेदिथ तथा धृतराष्ट्रचेष्टा विघाताज्जामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्दत्यनवधिदृशा अन्धेत मथुरां रथाद्यैर्द्योलब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः बद्धं बलादतबलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचिथैनं निःशेषदिग्जयसमाहृतविश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीम् भग्नः सलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यथितषोडशकृत्वयेवम् अक्षौहिणी शिव शिवास्य जघन्त विष्णो सम्भूय सैकनवति 300 तदानीम् अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या त्वष्ट्राविधाप्य पुरमाशु पयोधि मध्ये तत्राथ योगबलदः स्वजनाननैषीः पद्भ्यां त्वं पद्ममाली चकित इव पुरान्निर्गतो धावमानो म्लेच्छेषेणानुयातो वधसुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्घ्र्याहतेन धृतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्मि अखिलनृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्यां च भक्तिं धुतसकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्रार्थलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा चमूं यवनाहृतां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम्। श्रीकृष्णाय परब्रह्मणे नमः।